श्री गणेशाय नमः। अथ श्री वक्रतुंड गणेश कवचम्। मौलिं महेशपुत्रो व्यात् भालं पातु विनायकः। त्रिनेत्रः पातु मे नेत्रे शूर्पकर्णोऽवतु श्रुति। हेरम्बो रक्षतु घ्राणं मुखं पातु गजाननः। जिह्वां पातु गणेशो मे कण्ठं श्रीकण्ठवल्लभः। स्कन्धौ महाबलः पातु विघ्नः पातु मे भुजौ। करौ परशुभृत् पातु हृदयं स्कन्दपूर्वजः। मध्यं लम्बोदरः पातु नाभिं सिन्दूरभूषितः। जघनं पार्वतीपुत्रः सखिनी पातु पाशभृत्। जानुनी जगतां नाथो जङ्घे मूषकवाहनः। पादौ पद्मासनः पातु पादाधो दैत्यदर्पः। एकदन्तोग्रतः पातु पृष्ठे पातु गणाधिपः। पार्श्वयोर्मोदकाहारो दिग्विदिक्षु च सिद्धिदः। व्रजतस्तिष्ठतो वापि जाग्रतः स्वपतोष्णतः। चतुर्थी वल्लभो देवः पातु मे भुक्तिमुक्तिदः। इदं पवित्रं स्तोत्रं च चतुर्थ्यां नियतः पठेत्। सिन्दूररक्तः कुसुमैर्दूर्वया पूज्य विघ्नपम्। राजा राजसुतो राज पत्नी मन्त्री कुलं चलं। तस्यावश्यं भवेद्वश्यं विघ्नराजप्रसादतः। समन्त्रयन्त्रं यः स्तोत्रं करे संलिख्य धारयेत्। धनधान्यसमृद्धिः स्यात् तस्य नास्त्यत्र संशयः। अस्य मन्त्रः ऐं क्लीं ह्रीं वक्रतुण्डाय हुं रसलक्षं सदैकाग्र्यः षडङ्गन्यासपूर्वकं। हुत्वा तदन्ते विधिवत् अष्टद्रव्यं पयोघृतं। यं यं काममभिध्यायन् कुरुते कर्म किञ्चन तं तं सर्वमवाप्नोति वक्रतुण्डप्रसादतः। भृगुप्रणीतं यः स्तोत्रं पठते भुवि मानवः भवेदव्याहतैश्वर्यः स गणेशप्रसादतः। अथ श्री महागणपति मंगलमालिका स्तोत्रम्। श्रीकण्ठप्रेमपुत्राय गौरीवामाङ्कवासिने द्वात्रिंशद्रूपयुक्ताय श्रीगणेशाय मङ्गलम्। आदिपूज्याय देवाय दन्तमोदकधारिणे वल्लभाप्राणकान्ताय श्रीगणेशाय मङ्गलम्। लम्बोदराय शान्ताय चन्द्रगर्वापहारिणे गजाननाय प्रभवे श्रीगणेशाय मङ्गलम्। पञ्चहस्ताय वन्द्याय पाशाङ्कुशधराय च श्रीमते गजकर्णाय श्रीगणेशाय मङ्गलम्। द्वैमातुराय बालाय हेरम्बाय महात्मने विकटायाखुवाहाय श्रीगणेशाय मङ्गलम्। कृष्णशृङ्गायाजिताय क्षिप्राभीष्टार्थदायिने सिद्धिबुद्धिप्रमोदाय श्रीगणेशाय मङ्गलम्। विलम्बियज्ञसूत्राय सर्वविघ्ननिवारिणे दूर्वादलसुपूज्याय श्रीगणेशाय मङ्गलम्। महाकायाय भीमाय महासेनाग्रजन्मने त्रिपुरारिवरोद्धात्रे
श्रीगणेशाय मङ्गलम् सिन्दूररम्यवर्णाय नागबद्धोदराय च आमोदाय प्रमोदाय श्रीगणेशाय मङ्गलम् विघ्नकर्त्रे दुर्मुखाय विघ्नहर्त्रे शिवात्मने सुमुखायैकदन्ताय श्रीगणेशाय मङ्गलम् समस्तगणनाथाय विष्णवे धूमकेतवे त्र्यक्षाय फालचन्द्राय श्रीगणेशाय मङ्गलम् चतुर्थीशाय मान्याय सर्वविद्याप्रदायिने वक्रतुण्डाय कुब्जाय श्रीगणेशाय मङ्गलम् तुण्डिने कपिलाख्याय श्रेष्ठाय ऋणहारिणे उद्दण्डोद्दण्डरूपाय श्रीगणेशाय मङ्गलम् कष्टहर्त्रे द्विदेहाय भक्तिष्टजयदायिने विनायकाय विभवे श्रीगणेशाय मङ्गलम् सच्चिदानन्दरूपाय निर्गुणाय गुणात्मने वटवे लोकगुरवे श्रीगणेशाय मङ्गलम् श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च श्रीराजराजसेव्याय श्रीगणेशाय मङ्गलम् श्रीचामुण्डाकृपापात्र श्रीकृष्णेन्द्रविनिर्मितां विभूतिमातृकारम्यां कल्याणैश्वर्यदायिनीं श्रीमहागणनाथस्य शुभां मङ्गलमालिकां यः पठेत् सततं वाणीं लक्ष्मीं सिद्धिमवाप्नुयात् श्रीगणपति देवार्पणमस्तु। अथ श्री वक्रतुण्ड गणेश कवचम् मौलिं महेशपुत्रो व्यात् भालं पातु विनायकः त्रिनेत्रः पातु मे नेत्रे शूर्पकर्णोऽवतु श्रुति हेरम्बो रक्षतु घ्राणं मुखं पातु गजाननः जिह्वां पातु गणेशो मे कण्ठं श्रीकण्ठवल्लभः स्कन्धौ महाबलः पातु विघ्नः पातु मे भुजौ करौ परशुभृत् पातु हृदयं स्कन्दपूर्वजः मध्यं लम्बोदरः पातु नाभिं सिन्दूरभूषितः जघनं पार्वतीपुत्रः सखिनी पातु पाशभृत् जानुनी जगतां नाथो जङ्घे मूषकवाहनः पादौ पद्मासनः पातु पादाधो दैत्यदर्पः एकदन्तोग्रतः पातु पृष्ठे पातु गणाधिपः पार्श्वयोर्मोदकाहारो दिग्विदिक्षु च सिद्धिदः व्रजतस्तिष्ठतो वापि जाग्रतः स्वपतोष्णतः चतुर्थी वल्लभो देवः पातु मे भुक्तिमुक्तिदः इदं पवित्रं स्तोत्रं च चतुर्थ्यां नियतः पठेत् सिन्दूररक्तः कुसुमैर्दूर्वया पूज्य विघ्नपम् राजा राजसुतो राज पत्नी मन्त्री कुलं चलं तस्यावश्यं भवेद्वश्यं विघ्नराजप्रसादतः समन्त्रयन्त्रं यः स्तोत्रं करे संलिख्य धारयेत् धनधान्यसमृद्धिः स्यात् तस्य नास्त्यत्र संशयः। अस्य मन्त्रः ऐं क्लीं ह्रीं वक्रतुण्डाय हुं रसलक्षं सदैकाग्र्यः षडङ्गन्यासपूर्वकं हुत्वा तदन्ते विधिवत् अष्टद्रव्यं पयोघृतं यं यं काममभिध्यायन्
कुरुते कर्म किञ्चन तं तं सर्वमवाप्नोति वक्रतुण्डप्रसादतः। भृगुप्रणीतं यः स्तोत्रं पठते भुवि मानवः भवेदव्याहतैश्वर्यः स गणेशप्रसादतः। अथ श्री महागणपति मंगलमालिका स्तोत्र। श्रीकण्ठप्रेमपुत्राय गौरीवामाङ्कवासिने द्वात्रिंशद्रूपयुक्ताय श्रीगणेशाय मङ्गलम्। आदिपूज्याय देवाय दन्तमोदकधारिणे वल्लभाप्राणकान्ताय श्रीगणेशाय मङ्गलम्। लम्बोदराय शान्ताय चन्द्रगर्वापहारिणे गजाननाय प्रभवे श्रीगणेशाय मङ्गलम्। पञ्चहस्ताय वन्द्याय पाशाङ्कुशधराय च श्रीमते गजकर्णाय श्रीगणेशाय मङ्गलम्। द्वैमातुराय बालाय हेरम्बाय महात्मने विकटायाखुवाहाय श्रीगणेशाय मङ्गलम्। कृष्णशृङ्गायाजिताय क्षिप्राभीष्टार्थदायिने सिद्धिबुद्धिप्रमोदाय श्रीगणेशाय मङ्गलम्। विलम्बियज्ञसूत्राय सर्वविघ्ननिवारिणे दूर्वादलसुपूज्याय श्रीगणेशाय मङ्गलम्। महाकायाय भीमाय महासेनाग्रजन्मने त्रिपुरारिवरोद्धात्रे श्रीगणेशाय मङ्गलम्। सिन्दूररम्यवर्णाय नागबद्धोदराय च आमोदाय प्रमोदाय श्रीगणेशाय मङ्गलम्। विघ्नकर्त्रे दुर्मुखाय विघ्नहर्त्रे शिवात्मने सुमुखायैकदन्ताय श्रीगणेशाय मङ्गलम्। समस्तगणनाथाय विष्णवे धूमकेतवे त्र्यक्षाय फालचन्द्राय श्रीगणेशाय मङ्गलम्। चतुरथीशाय मान्याय सर्वविद्याप्रदायिने वक्रतुण्डाय कुब्जाय श्रीगणेशाय मङ्गलम्। तुण्डिने कपिलाख्याय श्रेष्ठाय ऋणहारिणे उद्दण्डोद्दण्डरूपाय श्रीगणेशाय मङ्गलम्। कष्टहर्त्रे द्विदेहाय भक्तेष्टजयदायिने विनायकाय विभवे श्रीगणेशाय मङ्गलम्। सच्चिदानन्दरूपाय निर्गुणाय गुणात्मने वटवे लोकगुरवे श्रीगणेशाय मङ्गलम्। श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च श्रीराजराजसेव्याय श्रीगणेशाय मङ्गलम्। श्रीचामुण्डाकृपापात्र श्रीकृष्णेन्द्रविनिर्मितां विभूतिमातृकारम्यां कल्याणैश्वर्यदायिनीं श्रीमहागणनाथस्य शुभां मङ्गलमालिकां यः पठेत् सततं वाणीं लक्ष्मीं सिद्धिमवाप्नुयात्। श्रीगणपति देवार्पणमस्तु। अथ श्री वक्रतुण्ड गणेश कवचम्। मौलिं महेशपुत्रो व्यात् भालं पातु विनायकः त्रिनेत्रः पातु मे नेत्रे शूर्पकर्णोऽवतु श्रुति हेरम्बो रक्षतु घ्राणं
मुखं पातु गजाननः जिह्वां पातु गणेशो मे कण्ठं श्रीकण्ठवल्लभः स्कन्धौ महाबलः पातु विघ्नः पातु मे भुजौ करौ परशुभृत् पातु हृदयं स्कन्दपूर्वजः मध्यं लम्बोदरः पातु नाभिं सिन्दूरभूषितः जघनं पार्वतीपुत्रः सखिनी पातु पाशभृत् जानुनी जगतां नाथो जङ्घे मूषकवाहनः पादौ पद्मासनः पातु पादाधो दैत्यदर्पः एकदन्तोग्रतः पातु पृष्ठे पातु गणाधिपः पार्श्वयोर्मोदकाहारो दिग्विदिक्षु च सिद्धिदः व्रजतस्तिष्ठतो वापि जाग्रतः स्वपतोष्णतः चतुर्थी वल्लभो देवः पातु मे भुक्तिमुक्तिदः इदं पवित्रं स्तोत्रं च चतुर्थ्यां नियतः पठेत् सिन्दूररक्तः कुसुमैर्दूर्वया पूज्य विघ्नपम् राजा राजसुतो राज पत्नी मन्त्री कुलं चलं तस्यावश्यं भवेद्वश्यं विघ्नराजप्रसादतः समन्त्रयन्त्रं यः स्तोत्रं करे संलिख्य धारयेत् धनधान्यसमृद्धिः स्यात् तस्य नास्त्यत्र संशयः अस्य मन्त्रः ऐं क्लीं ह्रीं वक्रतुण्डाय हुं रसलक्षं सदैकाग्र्यः षडङ्गन्यासपूर्वकं हुत्वा तदन्ते विधिवत् अष्टद्रव्यं पयोघृतं यं यं काममभिध्यायन् कुरुते कर्म किञ्चन तं तं सर्वमवाप्नोति वक्रतुण्डप्रसादतः भृगुप्रणीतं यः स्तोत्रं पठते भुवि मानवः भवेदव्याहतैश्वर्यः स गणेशप्रसादतः अथ श्री महागणपति मंगलमालिका स्तोत्र श्रीकण्ठप्रेमपुत्राय गौरीवामाङ्कवासिने द्वात्रिंशद्रूपयुक्ताय श्रीगणेशाय मङ्गलम् आदिपूज्याय देवाय दन्तमोदकधारिणे वल्लभाप्राणकान्ताय श्रीगणेशाय मङ्गलम् लम्बोदराय शान्ताय चन्द्रगर्वापहारिणे गजाननाय प्रभवे श्रीगणेशाय मङ्गलम् पञ्चहस्ताय वन्द्याय पाशाङ्कुशधराय च श्रीमते गजकर्णाय श्रीगणेशाय मङ्गलम् द्वैमातुराय बालाय हेरम्बाय महात्मने विकटायाखुवाहाय श्रीगणेशाय मङ्गलम् कृष्णशृङ्गायाजिताय क्षिप्राभीष्टार्थदायिने सिद्धिबुद्धिप्रमोदाय श्रीगणेशाय मङ्गलम् विलम्बियज्ञसूत्राय सर्वविघ्ननिवारिणे दूर्वादलसुपूज्याय श्रीगणेशाय मङ्गलम् महाकायाय भीमाय महासेनाग्रजन्मने त्रिपुरारिवरोद्धात्रे श्रीगणेशाय मङ्गलम् सिन्दूररम्यवर्णाय नागबद्धोदराय च आमोदाय प्रमोदाय श्रीगणेशाय मङ्गलम् विघ्नकर्त्रे दुर्मुखाय विघ्नहर्त्रे शिवात्मने सुमुखायैकदन्ताय श्रीगणेशाय मङ्गलम्
समस्तगणनाथाय विष्णवे धूमकेतवे त्र्यक्षाय फालचन्द्राय श्रीगणेशाय मङ्गलम् चतुरथीसाय मान्याय सर्वविद्याप्रदायिने वक्रतुण्डाय कुब्जाय श्रीगणेशाय मङ्गलम् तुण्डिने कपिलाख्याय श्रेष्ठाय ऋणहारिणे उद्दण्डोद्दण्डरूपाय श्रीगणेशाय मङ्गलम् कष्टहर्त्रे द्विदेहाय भक्तेष्टजयदायिने विनायकाय विभवे श्रीगणेशाय मङ्गलम् सच्चिदानन्दरूपाय निर्गुणाय गुणात्मने वटवे लोकगुरवे श्रीगणेशाय मङ्गलम् श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च श्रीराजराजसेव्याय श्रीगणेशाय मङ्गलम् श्रीचामुण्डाकृपापात्र श्रीकृष्णेन्द्रविनिर्मितां विभूतिमातृकारम्यां कल्याणैश्वर्यदायिनीं श्रीमहागणनाथस्य शुभां मङ्गलमालिकां यः पठेत् सततं वाणीं लक्ष्मीं सिद्धिमवाप्नुयात् श्रीगणपति देवार्पणमस्तु। अथ श्री वक्रतुण्ड गणेश कवचम् मौलिं महेशपुत्रो व्यात् भालं पातु विनायकः त्रिनेत्रः पातु मे नेत्रे शूर्पकर्णोऽवतु श्रुति हेरम्बो रक्षतु घ्राणं मुखं पातु गजाननः जिह्वां पातु गणेशो मे कण्ठं श्रीकण्ठवल्लभः स्कन्धौ महाबलः पातु विघ्नः पातु मे भुजौ करौ परशुभृत् पातु हृदयं स्कन्दपूर्वजः मध्यं लम्बोदरः पातु नाभिं सिन्दूरभूषितः जघनं पार्वतीपुत्रः सखिनी पातु पाशभृत् जानुनी जगतां नाथो जङ्घे मूषकवाहनः पादौ पद्मासनः पातु पादाधो दैत्यदर्पः एकदन्तोग्रतः पातु पृष्ठे पातु गणाधिपः पार्श्वयोर्मोदकाहारो दिग्विदिक्षु च सिद्धिदः व्रजतस्तिष्ठतो वापि जाग्रतः स्वपतोष्णतः चतुर्थी वल्लभो देवः पातु मे भुक्तिमुक्तिदः इदं पवित्रं स्तोत्रं च चतुर्थ्यां नियतः पठेत् सिन्दूररक्तः कुसुमैर्दूर्वया पूज्य विघ्नपम् राजा राजसुतो राज पत्नी मन्त्री कुलं चलं तस्यावश्यं भवेद्वश्यं विघ्नराजप्रसादतः समन्त्रयन्त्रं यः स्तोत्रं करे संलिख्य धारयेत् धनधान्यसमृद्धिः स्यात् तस्य नास्त्यत्र संशयः। अस्य मन्त्रः ऐं क्लीं ह्रीं वक्रतुण्डाय हुं रसलक्षं सदैकाग्र्यः षडङ्गन्यासपूर्वकं हुत्वा तदन्ते विधिवत् अष्टद्रव्यं पयोघृतं यं यं काममभिध्यायन् कुरुते कर्म किञ्चन तं तं सर्वमवाप्नोति वक्रतुण्डप्रसादतः। भृगुप्रणीतं यः स्तोत्रं पठते भुवि मानवः भवेदव्याहतैश्वर्यः स गणेशप्रसादतः। अथ श्री महागणपति मंगलमालिका स्तोत्रम्।
श्रीकण्ठप्रेमपुत्राय गौरीवामाङ्कवासिने द्वात्रिंशद्रूपयुक्ताय श्रीगणेशाय मङ्गलम् आदिपूज्याय देवाय दन्तमोदकधारिणे वल्लभाप्राणकान्ताय श्रीगणेशाय मङ्गलम् लम्बोदराय शान्ताय चन्द्रगर्वापहारिणे गजाननाय प्रभवे श्रीगणेशाय मङ्गलम् पञ्चहस्ताय वन्द्याय पाशाङ्कुशधराय च श्रीमते गजकर्णाय श्रीगणेशाय मङ्गलम् द्वैमातुराय बालाय हेरम्बाय महात्मने विकटायाखुवाहाय श्रीगणेशाय मङ्गलम् कृष्णशृङ्गायाजिताय क्षिप्राभीष्टार्थदायिने सिद्धिबुद्धिप्रमोदाय श्रीगणेशाय मङ्गलम् विलम्बियज्ञसूत्राय सर्वविघ्ननिवारिणे दूर्वादलसुपूज्याय श्रीगणेशाय मङ्गलम् महाकायाय भीमाय महासेनाग्रजन्मने त्रिपुरारिवरोद्धात्रे श्रीगणेशाय मङ्गलम् सिन्दूररम्यवर्णाय नागबद्धोदराय च आमोदाय प्रमोदाय श्रीगणेशाय मङ्गलम् विघ्नकर्त्रे दुर्मुखाय विघ्नहर्त्रे शिवात्मने सुमुखायैकदन्ताय श्रीगणेशाय मङ्गलम् समस्तगणनाथाय विष्णवे धूमकेतवे त्र्यक्षाय फालचन्द्राय श्रीगणेशाय मङ्गलम् चतुर्थीशाय मान्याय सर्वविद्याप्रदायिने वक्रतुण्डाय कुब्जाय श्रीगणेशाय मङ्गलम् तुण्डिने कपिलाख्याय श्रेष्ठाय ऋणहारिणे उद्दण्डोद्दण्डरूपाय श्रीगणेशाय मङ्गलम् कष्टहर्त्रे द्विदेहाय भक्तिष्टजयदायिने विनायकाय विभवे श्रीगणेशाय मङ्गलम् सच्चिदानन्दरूपाय निर्गुणाय गुणात्मने वटवे लोकगुरवे श्रीगणेशाय मङ्गलम् श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च श्रीराजराजसेव्याय श्रीगणेशाय मङ्गलम् श्रीचामुण्डाकृपापात्र श्रीकृष्णेन्द्रविनिर्मितां विभूतिमातृकारम्यां कल्याणैश्वर्यदायिनीं श्रीमहागणनाथस्य शुभां मङ्गलमालिकां यः पठेत् सततं वाणीं लक्ष्मीं सिद्धिमवाप्नुयात् श्रीगणपति देवार्पणमस्तु। अथ श्री वक्रतुण्ड गणेश कवचम् मौलिं महेशपुत्रो व्यात् भालं पातु विनायकः त्रिनेत्रः पातु मे नेत्रे शूर्पकर्णोऽवतु श्रुति हेरम्बो रक्षतु घ्राणं मुखं पातु गजाननः जिह्वां पातु गणेशो मे कण्ठं श्रीकण्ठवल्लभः स्कन्धौ महाबलः पातु विघ्नः पातु मे भुजौ करौ परशुभृत् पातु हृदयं स्कन्दपूर्वजः मध्यं लम्बोदरः पातु नाभिं सिन्दूरभूषितः जघनं पार्वतीपुत्रः
सखिनी पातु पाशभृत् जानुनी जगतां नाथो जङ्घे मूषकवाहनः पादौ पद्मासनः पातु पादाधो दैत्यदर्पः एकदन्तोग्रतः पातु पृष्ठे पातु गणाधिपः पार्श्वयोर्मोदकाहारो दिग्विदिक्षु च सिद्धिदः व्रजतस्तिष्ठतो वापि जाग्रतः स्वपतोष्णतः चतुर्थी वल्लभो देवः पातु मे भुक्तिमुक्तिदः इदं पवित्रं स्तोत्रं च चतुर्थ्यां नियतः पठेत् सिन्दूररक्तः कुसुमैर्दूर्वया पूज्य विघ्नपम् राजा राजसुतो राज पत्नी मन्त्री कुलं चलं तस्यावश्यं भवेद्वश्यं विघ्नराजप्रसादतः समन्त्रयन्त्रं यः स्तोत्रं करे संलिख्य धारयेत् धनधान्यसमृद्धिः स्यात् तस्य नास्त्यत्र संशयः अस्य मन्त्रः ऐं क्लीं ह्रीं वक्रतुण्डाय हुं रसलक्षं सदैकाग्र्यः षडङ्गन्यासपूर्वकं हुत्वा तदन्ते विधिवत् अष्टद्रव्यं पयोघृतं यं यं काममभिध्यायन् कुरुते कर्म किञ्चन तं तं सर्वमवाप्नोति वक्रतुण्डप्रसादतः भृगुप्रणीतं यः स्तोत्रं पठते भुवि मानवः भवेदव्याहतैश्वर्यः स गणेशप्रसादतः अथ श्री महागणपति मंगलमालिका स्तोत्र श्रीकण्ठप्रेमपुत्राय गौरीवामाङ्कवासिने द्वात्रिंशद्रूपयुक्ताय श्रीगणेशाय मङ्गलम् आदिपूज्याय देवाय दन्तमोदकधारिणे वल्लभाप्राणकान्ताय श्रीगणेशाय मङ्गलम् लम्बोदराय शान्ताय चन्द्रगर्वापहारिणे गजाननाय प्रभवे श्रीगणेशाय मङ्गलम् पञ्चहस्ताय वन्द्याय पाशाङ्कुशधराय च श्रीमते गजकर्णाय श्रीगणेशाय मङ्गलम् द्वैमातुराय बालाय हेरम्बाय महात्मने विकटायाखुवाहाय श्रीगणेशाय मङ्गलम् कृष्णशृङ्गायाजिताय क्षिप्राभीष्टार्थदायिने सिद्धिबुद्धिप्रमोदाय श्रीगणेशाय मङ्गलम् विलम्बियज्ञसूत्राय सर्वविघ्ननिवारिणे दूर्वादलसुपूज्याय श्रीगणेशाय मङ्गलम् महाकायाय भीमाय महासेनाग्रजन्मने त्रिपुरारिवरोद्धात्रे श्रीगणेशाय मङ्गलम् सिन्दूररम्यवर्णाय नागबद्धोदराय च आमोदाय प्रमोदाय श्रीगणेशाय मङ्गलम् विघ्नकर्त्रे दुर्मुखाय विघ्नहर्त्रे शिवात्मने सुमुखायैकदन्ताय श्रीगणेशाय मङ्गलम् समस्तगणनाथाय विष्णवे धूमकेतवे त्र्यक्षाय फालचन्द्राय श्रीगणेशाय मङ्गलम् चतुर्थीशाय मान्याय सर्वविद्याप्रदायिने वक्रतुण्डाय कुब्जाय श्रीगणेशाय मङ्गलम् तुण्डिने कपिलाख्याय
श्रेष्ठाय ऋणहारिणे उद्दण्डोद्दण्डरूपाय श्रीगणेशाय मङ्गलम् कष्टहर्त्रे द्विदेहाय भक्तेष्टजयदायिने विनायकाय विभवे श्रीगणेशाय मङ्गलम् सच्चिदानन्दरूपाय निर्गुणाय गुणात्मने वटवे लोकगुरवे श्रीगणेशाय मङ्गलम् श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च श्रीराजराजसेव्याय श्रीगणेशाय मङ्गलम् श्रीचामुण्डाकृपापात्र श्रीकृष्णेन्द्रविनिर्मितां विभूतिमातृकारम्यां कल्याणैश्वर्यदायिनीं श्रीमहागणनाथस्य शुभां मङ्गलमालिकां यः पठेत् सततं वाणीं लक्ष्मीं सिद्धिमवाप्नुयात् श्रीगणपति देवार्पणमस्तु। अथ श्री वक्रतुण्ड गणेश कवचम् मौलिं महेशपुत्रो व्यात् भालं पातु विनायकः त्रिनेत्रः पातु मे नेत्रे शूर्पकर्णोऽवतु श्रुति हेरम्बो रक्षतु घ्राणं मुखं पातु गजाननः जिह्वां पातु गणेशो मे कण्ठं श्रीकण्ठवल्लभः स्कन्धौ महाबलः पातु विघ्नः पातु मे भुजौ करौ परशुभृत् पातु हृदयं स्कन्दपूर्वजः मध्यं लम्बोदरः पातु नाभिं सिन्दूरभूषितः जघनं पार्वतीपुत्रः सखिनी पातु पाशभृत् जानुनी जगतां नाथो जङ्घे मूषकवाहनः पादौ पद्मासनः पातु पादाधो दैत्यदर्पः एकदन्तोग्रतः पातु पृष्ठे पातु गणाधिपः पार्श्वयोर्मोदकाहारो दिग्विदिक्षु च सिद्धिदः व्रजतस्तिष्ठतो वापि जाग्रतः स्वपतोष्णतः चतुर्थी वल्लभो देवः पातु मे भुक्तिमुक्तिदः इदं पवित्रं स्तोत्रं च चतुर्थ्यां नियतः पठेत् सिन्दूररक्तः कुसुमैर्दूर्वया पूज्य विघ्नपम् राजा राजसुतो राज पत्नी मन्त्री कुलं चलं तस्यावश्यं भवेद्वश्यं विघ्नराजप्रसादतः समन्त्रयन्त्रं यः स्तोत्रं करे संलिख्य धारयेत् धनधान्यसमृद्धिः स्यात् तस्य नास्त्यत्र संशयः। अस्य मन्त्रः ऐं क्लीं ह्रीं वक्रतुण्डाय हुं रसलक्षं सदैकाग्र्यः षडङ्गन्यासपूर्वकं हुत्वा तदन्ते विधिवत् अष्टद्रव्यं पयोघृतं यं यं काममभिध्यायन् कुरुते कर्म किञ्चन तं तं सर्वमवाप्नोति वक्रतुण्डप्रसादतः। भृगुप्रणीतं यः स्तोत्रं पठते भुवि मानवः भवेदव्याहतैश्वर्यः स गणेशप्रसादतः। अथ श्री महागणपति मंगलमालिका स्तोत्र। श्रीकण्ठप्रेमपुत्राय गौरीवामाङ्कवासिने द्वात्रिंशद्रूपयुक्ताय श्रीगणेशाय मङ्गलम् आदिपूज्याय देवाय दन्तमोदकधारिणे वल्लभाप्राणकान्ताय श्रीगणेशाय मङ्गलम् लम्बोदराय शान्ताय
चन्द्रगर्वापहारिणे गजाननाय प्रभवे श्रीगणेशाय मङ्गलम् पञ्चहस्ताय वन्द्याय पाशाङ्कुशधराय च श्रीमते गजकर्णाय श्रीगणेशाय मङ्गलम् द्वैमातुराय बालाय हेरम्बाय महात्मने विकटायाखुवाहाय श्रीगणेशाय मङ्गलम् कृष्णशृङ्गायाजिताय क्षिप्राभीष्टार्थदायिने सिद्धिबुद्धिप्रमोदाय श्रीगणेशाय मङ्गलम् विलम्बियज्ञसूत्राय सर्वविघ्ननिवारिणे दूर्वादलसुपूज्याय श्रीगणेशाय मङ्गलम् महाकायाय भीमाय महासेनाग्रजन्मने त्रिपुरारिवरोद्धात्रे श्रीगणेशाय मङ्गलम् सिन्दूररम्यवर्णाय नागबद्धोदराय च आमोदाय प्रमोदाय श्रीगणेशाय मङ्गलम् विघ्नकर्त्रे दुर्मुखाय विघ्नहर्त्रे शिवात्मने सुमुखायैकदन्ताय श्रीगणेशाय मङ्गलम् समस्तगणनाथाय विष्णवे धूमकेतवे त्र्यक्षाय फालचन्द्राय श्रीगणेशाय मङ्गलम् चतुरथीशाय मान्याय सर्वविद्याप्रदायिने वक्रतुण्डाय कुब्जाय श्रीगणेशाय मङ्गलम् तुण्डिने कपिलाख्याय श्रेष्ठाय ऋणहारिणे उद्दण्डोद्दण्डरूपाय श्रीगणेशाय मङ्गलम् कष्टहर्त्रे द्विदेहाय भक्तेष्टजयदायिने विनायकाय विभवे श्रीगणेशाय मङ्गलम् सच्चिदानन्दरूपाय निर्गुणाय गुणात्मने वटवे लोकगुरवे श्रीगणेशाय मङ्गलम् श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च श्रीराजराजसेव्याय श्रीगणेशाय मङ्गलम् श्रीचामुण्डाकृपापात्र श्रीकृष्णेन्द्रविनिर्मितां विभूतिमातृकारम्यां कल्याणैश्वर्यदायिनीं श्रीमहागणनाथस्य शुभां मङ्गलमालिकां यः पठेत् सततं वाणीं लक्ष्मीं सिद्धिमवाप्नुयात् श्रीगणपति देवार्पणमस्तु। अथ श्री वक्रतुण्ड गणेश कवचम् मौलिं महेशपुत्रो व्यात् भालं पातु विनायकः त्रिनेत्रः पातु मे नेत्रे शूर्पकर्णोऽवतु श्रुति हेरम्बो रक्षतु घ्राणं मुखं पातु गजाननः जिह्वां पातु गणेशो मे कण्ठं श्रीकण्ठवल्लभः स्कन्धौ महाबलः पातु विघ्नः पातु मे भुजौ करौ परशुभृत् पातु हृदयं स्कन्दपूर्वजः मध्यं लम्बोदरः पातु नाभिं सिन्दूरभूषितः जघनं पार्वतीपुत्रः सखिनी पातु पाशभृत् जानुनी जगतां नाथो जङ्घे मूषकवाहनः पादौ पद्मासनः पातु पादाधो दैत्यदर्पः एकदन्तोग्रतः पातु पृष्ठे पातु गणाधिपः पार्श्वयोर्मोदकाहारो दिग्विदिक्षु च सिद्धिदः
व्रजतस्तिष्ठतो वापि जाग्रतः स्वपतोष्णतः चतुर्थी वल्लभो देवः पातु मे भुक्तिमुक्तिदः। इदं पवित्रं स्तोत्रं च चतुर्थ्यां नियतः पठेत्। सिन्दूररक्तः कुसुमैर्दूर्वया पूज्य विघ्नपम्। राजा राजसुतो राज पत्नी मन्त्री कुलं चलं तस्यावश्यं भवेद्वश्यं विघ्नराज प्रसादतः। समन्त्रयन्त्रं यः स्तोत्रं करे संलिख्य धारयेत् धनधान्यसमृद्धिः स्यात् तस्य नास्त्यत्र संशयः। अस्य मन्त्रः ऐं क्लीं ह्रीं वक्रतुण्डाय हुं रसलक्षं सदैकाग्र्यः षडङ्गन्यासपूर्वकं हुत्वा तदन्ते विधिवत् अष्टद्रव्यं पयोघृतं। यं यं काममभिध्यायन् कुरुते कर्म किञ्चन तं तं सर्वमवाप्नोति वक्रतुण्डप्रसादतः। भृगुप्रणीतं यः स्तोत्रं पठते भुवि मानवः भवेदव्याहतैश्वर्यः स गणेशप्रसादतः। अथ श्री महागणपति मंगलमालिका स्तोत्र। श्रीकण्ठप्रेमपुत्राय गौरीवामाङ्कवासिने द्वात्रिंशद्रूपयुक्ताय श्रीगणेशाय मङ्गलम्। आदिपूज्याय देवाय दन्तमोदकधारिणे वल्लभाप्राणकान्ताय श्रीगणेशाय मङ्गलम्। लम्बोदराय शान्ताय चन्द्रगर्वापहारिणे गजाननाय प्रभवे श्रीगणेशाय मङ्गलम्। पञ्चहस्ताय वन्द्याय पाशाङ्कुशधराय च श्रीमते गजकर्णाय श्रीगणेशाय मङ्गलम्। द्वैमातुराय बालाय हेरम्बाय महात्मने विकटायाखुवाहाय श्रीगणेशाय मङ्गलम्। कृष्णशृङ्गायाजिताय क्षिप्राभीष्टार्थदायिने सिद्धिबुद्धिप्रमोदाय श्रीगणेशाय मङ्गलम्। विलम्बियज्ञसूत्राय सर्वविघ्ननिवारिणे दूर्वादलसुपूज्याय श्रीगणेशाय मङ्गलम्। महाकायाय भीमाय महासेनाग्रजन्मने त्रिपुरारिवरोद्धात्रे श्रीगणेशाय मङ्गलम्। सिन्दूररम्यवर्णाय नागबद्धोदराय च आमोदाय प्रमोदाय श्रीगणेशाय मङ्गलम्। विघ्नकर्त्रे दुर्मुखाय विघ्नहर्त्रे शिवात्मने सुमुखायैकदन्ताय श्रीगणेशाय मङ्गलम्। समस्तगणनाथाय विष्णवे धूमकेतवे त्र्यक्षाय फालचन्द्राय श्रीगणेशाय मङ्गलम्। चतुर्थीशाय मान्याय सर्वविद्याप्रदायिने वक्रतुण्डाय कुब्जाय श्रीगणेशाय मङ्गलम्। तुण्डिने कपिलाख्याय श्रेष्ठाय ऋणहारिणे उद्दण्डोद्दण्डरूपाय श्रीगणेशाय मङ्गलम्। कष्टहर्त्रे द्विदेहाय भक्तेष्टजयदायिने विनायकाय विभवे श्रीगणेशाय मङ्गलम्। सच्चिदानन्दरूपाय निर्गुणाय गुणात्मने
वटवे लोकगुरवे श्रीगणेशाय मङ्गलम्। श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च श्रीराजराजसेव्याय श्रीगणेशाय मङ्गलम्। श्रीचामुण्डाकृपापात्र श्रीकृष्णेन्द्रविनिर्मितां विभूतिमातृकारम्यां कल्याणैश्वर्यदायिनीं श्रीमहागणनाथस्य शुभां मङ्गलमालिकां यः पठेत् सततं वाणीं लक्ष्मीं सिद्धिमवाप्नुयात्। श्रीगणपति देवार्पणमस्तु। अथ श्री वक्रतुण्ड गणेश कवचम्। मौलिं महेशपुत्रो व्यात् भालं पातु विनायकः। त्रिनेत्रः पातु मे नेत्रे शूर्पकर्णोऽवतु श्रुति। हेरम्बो रक्षतु घ्राणं मुखं पातु गजाननः। जिह्वां पातु गणेशो मे कण्ठं श्रीकण्ठवल्लभः। स्कन्धौ महाबलः पातु विघ्नः पातु मे भुजौ। करौ परशुभृत् पातु हृदयं स्कन्दपूर्वजः। मध्यं लम्बोदरः पातु नाभिं सिन्दूरभूषितः। जघनं पार्वतीपुत्रः सखिनी पातु पाशभृत्। जानुनी जगतां नाथो जङ्घे मूषकवाहनः। पादौ पद्मासनः पातु पादाधो दैत्यदर्पः। एकदन्तोग्रतः पातु पृष्ठे पातु गणाधिपः। पार्श्वयोर्मोदकाहारो दिग्विदिक्षु च सिद्धिदः। व्रजतस्तिष्ठतो वापि जाग्रतः स्वपतोष्णतः। चतुर्थी वल्लभो देवः पातु मे भुक्तिमुक्तिदः। इदं पवित्रं स्तोत्रं च चतुर्थ्यां नियतः पठेत्। सिन्दूररक्तः कुसुमैर्दूर्वया पूज्य विघ्नपम्। राजा राजसुतो राज पत्नी मन्त्री कुलं चलं। तस्यावश्यं भवेद्वश्यं विघ्नराजप्रसादतः। समन्त्रयन्त्रं यः स्तोत्रं करे संलिख्य धारयेत्। धनधान्यसमृद्धिः स्यात् तस्य नास्त्यत्र संशयः। अस्य मन्त्रः ऐं क्लीं ह्रीं वक्रतुण्डाय हुं रसलक्षं सदैकाग्र्यः षडङ्गन्यासपूर्वकं हुत्वा तदन्ते विधिवत् अष्टद्रव्यं पयोघृतं। यं यं काममभिध्यायन् कुरुते कर्म किञ्चन तं तं सर्वमवाप्नोति वक्रतुण्डप्रसादतः। भृगुप्रणीतं यः स्तोत्रं पठते भुवि मानवः भवेदव्याहतैश्वर्यः स गणेशप्रसादतः। अथ श्री महागणपति मंगलमालिका स्तोत्र। श्रीकण्ठप्रेमपुत्राय गौरीवामाङ्कवासिने द्वात्रिंशद्रूपयुक्ताय श्रीगणेशाय मङ्गलम्। आदिपूज्याय देवाय दन्तमोदकधारिणे वल्लभाप्राणकान्ताय श्रीगणेशाय मङ्गलम्। लम्बोदराय शान्ताय चन्द्रगर्वापहारिणे गजाननाय प्रभवे श्रीगणेशाय मङ्गलम्। पञ्चहस्ताय वन्द्याय पाशाङ्कुशधराय च श्रीमते गजकर्णाय श्रीगणेशाय मङ्गलम्। द्वैमातुराय बालाय हेरम्बाय महात्मने
विकटायाखुवाहाय श्रीगणेशाय मङ्गलम् कृष्णशृङ्गायाजिताय क्षिप्राभीष्टार्थदायिने सिद्धिबुद्धिप्रमोदाय श्रीगणेशाय मङ्गलम् विलम्बियज्ञसूत्राय सर्वविघ्ननिवारिणे दूर्वादलसुपूज्याय श्रीगणेशाय मङ्गलम् महाकायाय भीमाय महासेनाग्रजन्मने त्रिपुरारिवरोद्धात्रे श्रीगणेशाय मङ्गलम् सिन्दूररम्यवर्णाय नागबद्धोदराय च आमोदाय प्रमोदाय श्रीगणेशाय मङ्गलम् विघ्नकर्त्रे दुर्मुखाय विघ्नहर्त्रे शिवात्मने सुमुखायैकदन्ताय श्रीगणेशाय मङ्गलम् समस्तगणनाथाय विष्णवे धूमकेतवे त्र्यक्षाय फालचन्द्राय श्रीगणेशाय मङ्गलम् चतुर्थीशाय मान्याय सर्वविद्याप्रदायिने वक्रतुण्डाय कुब्जाय श्रीगणेशाय मङ्गलम् तुण्डिने कपिलाख्याय श्रेष्ठाय ऋणहारिणे उद्दण्डोद्दण्डरूपाय श्रीगणेशाय मङ्गलम् कष्टहर्त्रे द्विदेहाय भक्तिष्टजयदायिने विनायकाय विभवे श्रीगणेशाय मङ्गलम् सच्चिदानन्दरूपाय निर्गुणाय गुणात्मने वटवे लोकगुरवे श्रीगणेशाय मङ्गलम् श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च श्रीराजराजसेव्याय श्रीगणेशाय मङ्गलम् श्रीचामुण्डाकृपापात्र श्रीकृष्णेन्द्रविनिर्मितां विभूतिमातृकारम्यां कल्याणैश्वर्यदायिनीं श्रीमहागणनाथस्य शुभां मङ्गलमालिकां यः पठेत् सततं वाणीं लक्ष्मीं सिद्धिमवाप्नुयात् श्रीगणपति देवार्पणमस्तु। अथ श्री वक्रतुण्ड गणेश कवचम् मौलिं महेशपुत्रो व्यात् भालं पातु विनायकः त्रिनेत्रः पातु मे नेत्रे शूर्पकर्णोऽवतु श्रुति हेरम्बो रक्षतु घ्राणं मुखं पातु गजाननः जिह्वां पातु गणेशो मे कण्ठं श्रीकण्ठवल्लभः स्कन्धौ महाबलः पातु विघ्नः पातु मे भुजौ करौ परशुभृत् पातु हृदयं स्कन्दपूर्वजः मध्यं लम्बोदरः पातु नाभिं सिन्दूरभूषितः जघनं पार्वतीपुत्रः सखिनी पातु पाशभृत् जानुनी जगतां नाथो जङ्घे मूषकवाहनः पादौ पद्मासनः पातु पादाधो दैत्यदर्पः एकदन्तोग्रतः पातु पृष्ठे पातु गणाधिपः पार्श्वयोर्मोदकाहारो दिग्विदिक्षु च सिद्धिदः व्रजतस्तिष्ठतो वापि जाग्रतः स्वपतोष्णतः चतुर्थी वल्लभो देवः पातु मे भुक्तिमुक्तिदः इदं पवित्रं स्तोत्रं च चतुर्थ्यां नियतः पठेत् सिन्दूररक्तः कुसुमैर्दूर्वया पूज्य विघ्नपम् राजा राजसुतो राज
पत्नी मन्त्री कुलं चलं तस्यावश्यं भवेद्वश्यं विघ्नराजप्रसादतः समन्त्रयन्त्रं यः स्तोत्रं करे संलिख्य धारयेत् धनधान्यसमृद्धिः स्यात् तस्य नास्त्यत्र संशयः। अस्य मन्त्रः ऐं क्लीं ह्रीं वक्रतुण्डाय हुं रसलक्षं सदैकाग्र्यः षडङ्गन्यासपूर्वकं हुत्वा तदन्ते विधिवत् अष्टद्रव्यं पयोघृतं यं यं काममभिध्यायन् कुरुते कर्म किञ्चन तं तं सर्वमवाप्नोति वक्रतुण्डप्रसादतः। भृगुप्रणीतं यः स्तोत्रं पठते भुवि मानवः भवेदव्याहतैश्वर्यः स गणेशप्रसादतः। अथ श्री महागणपति मंगलमालिका स्तोत्र। श्रीकण्ठप्रेमपुत्राय गौरीवामाङ्कवासिने द्वात्रिंशद्रूपयुक्ताय श्रीगणेशाय मङ्गलम्। आदिपूज्याय देवाय दन्तमोदकधारिणे वल्लभाप्राणकान्ताय श्रीगणेशाय मङ्गलम्। लम्बोदराय शान्ताय चन्द्रगर्वापहारिणे गजाननाय प्रभवे श्रीगणेशाय मङ्गलम्। पञ्चहस्ताय वन्द्याय पाशाङ्कुशधराय च श्रीमते गजकर्णाय श्रीगणेशाय मङ्गलम्। द्वैमातुराय बालाय हेरम्बाय महात्मने विकटायाखुवाहाय श्रीगणेशाय मङ्गलम्। कृष्णशृङ्गायाजिताय क्षिप्राभीष्टार्थदायिने सिद्धिबुद्धिप्रमोदाय श्रीगणेशाय मङ्गलम्। विलम्बियज्ञसूत्राय सर्वविघ्ननिवारिणे दूर्वादलसुपूज्याय श्रीगणेशाय मङ्गलम्। महाकायाय भीमाय महासेनाग्रजन्मने त्रिपुरारिवरोद्धात्रे श्रीगणेशाय मङ्गलम्। सिन्दूररम्यवर्णाय नागबद्धोदराय च आमोदाय प्रमोदाय श्रीगणेशाय मङ्गलम्। विघ्नकर्त्रे दुर्मुखाय विघ्नहर्त्रे शिवात्मने सुमुखायैकदन्ताय श्रीगणेशाय मङ्गलम्। समस्तगणनाथाय विष्णवे धूमकेतवे त्र्यक्षाय फालचन्द्राय श्रीगणेशाय मङ्गलम्। चतुर्थीशाय मान्याय सर्वविद्याप्रदायिने वक्रतुण्डाय कुब्जाय श्रीगणेशाय मङ्गलम्। तुण्डिने कपिलाख्याय श्रेष्ठाय ऋणहारिणे उद्दण्डोद्दण्डरूपाय श्रीगणेशाय मङ्गलम्। कष्टहर्त्रे द्विदेहाय भक्तेष्टजयदायिने विनायकाय विभवे श्रीगणेशाय मङ्गलम्। सच्चिदानन्दरूपाय निर्गुणाय गुणात्मने वटवे लोकगुरवे श्रीगणेशाय मङ्गलम्। श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च श्रीराजराजसेव्याय श्रीगणेशाय मङ्गलम्। श्रीचामुण्डाकृपापात्र श्रीकृष्णेन्द्रविनिर्मितां विभूतिमातृकारम्यां
कल्याणैश्वर्यदायिनीं श्रीमहागणनाथस्य शुभां मङ्गलमालिकां यः पठेत् सततं वाणीं लक्ष्मीं सिद्धिमवाप्नुयात्। श्रीगणपति देवार्पणमस्तु। अथ श्री वक्रतुण्ड गणेश कवचम्। मौलिं महेशपुत्रो व्यात् भालं पातु विनायकः। त्रिनेत्रः पातु मे नेत्रे शूर्पकर्णोऽवतु श्रुति। हेरम्बो रक्षतु घ्राणं मुखं पातु गजाननः। जिह्वां पातु गणेशो मे कण्ठं श्रीकण्ठवल्लभः। स्कन्धौ महाबलः पातु विघ्नः पातु मे भुजौ। करौ परशुभृत् पातु हृदयं स्कन्दपूर्वजः। मध्यं लम्बोदरः पातु नाभिं सिन्दूरभूषितः। जघनं पार्वतीपुत्रः सखिनी पातु पाशभृत्। जानुनी जगतां नाथो जङ्घे मूषकवाहनः। पादौ पद्मासनः पातु पादाधो दैत्यदर्पः। एकदन्तोग्रतः पातु पृष्ठे पातु गणाधिपः। पार्श्वयोर्मोदकाहारो दिग्विदिक्षु च सिद्धिदः। व्रजतस्तिष्ठतो वापि जाग्रतः स्वपतोष्णतः। चतुर्थी वल्लभो देवः पातु मे भुक्तिमुक्तिदः। इदं पवित्रं स्तोत्रं च चतुर्थ्यां नियतः पठेत्। सिन्दूररक्तः कुसुमैर्दूर्वया पूज्य विघ्नपम्। राजा राजसुतो राज पत्नी मन्त्री कुलं चलं। तस्यावश्यं भवेद्वश्यं विघ्नराजप्रसादतः। समन्त्रयन्त्रं यः स्तोत्रं करे संलिख्य धारयेत्। धनधान्यसमृद्धिः स्यात् तस्य नास्त्यत्र संशयः। अस्य मन्त्रः ऐं क्लीं ह्रीं वक्रतुण्डाय हुं रसलक्षं सदैकाग्र्यः षडङ्गन्यासपूर्वकं। हुत्वा तदन्ते विधिवत् अष्टद्रव्यं पयोघृतं। यं यं काममभिध्यायन् कुरुते कर्म किञ्चन तं तं सर्वमवाप्नोति वक्रतुण्डप्रसादतः। भृगुप्रणीतं यः स्तोत्रं पठते भुवि मानवः भवेदव्याहतैश्वर्यः स गणेशप्रसादतः। अथ श्री महागणपति मंगलमालिका स्तोत्रम्। श्रीकण्ठप्रेमपुत्राय गौरीवामाङ्कवासिने द्वात्रिंशद्रूपयुक्ताय श्रीगणेशाय मङ्गलम्। आदिपूज्याय देवाय दन्तमोदकधारिणे वल्लभाप्राणकान्ताय श्रीगणेशाय मङ्गलम्। लम्बोदराय शान्ताय चन्द्रगर्वापहारिणे गजाननाय प्रभवे श्रीगणेशाय मङ्गलम्। पञ्चहस्ताय वन्द्याय पाशाङ्कुशधराय च श्रीमते गजकर्णाय श्रीगणेशाय मङ्गलम्। द्वैमातुराय बालाय हेरम्बाय महात्मने विकटायाखुवाहाय श्रीगणेशाय मङ्गलम्। कृष्णशृङ्गायाजिताय क्षिप्राभीष्टार्थदायिने सिद्धिबुद्धिप्रमोदाय श्रीगणेशाय मङ्गलम्। विलम्बियज्ञसूत्राय सर्वविघ्ननिवारिणे दूर्वादलसुपूज्याय
श्रीगणेशाय मङ्गलम्। महाकायाय भीमाय महासेनाग्रजन्मने त्रिपुरारिवरोद्धात्रे श्रीगणेशाय मङ्गलम्। सिन्दूररम्यवर्णाय नागबद्धोदराय च आमोदाय प्रमोदाय श्रीगणेशाय मङ्गलम्। विघ्नकर्त्रे दुर्मुखाय विघ्नहर्त्रे शिवात्मने सुमुखायैकदन्ताय श्रीगणेशाय मङ्गलम्। समस्तगणनाथाय विष्णवे धूमकेतवे त्र्यक्षाय फालचन्द्राय श्रीगणेशाय मङ्गलम्। चतुर्थीशाय मान्याय सर्वविद्याप्रदायिने वक्रतुण्डाय कुब्जाय श्रीगणेशाय मङ्गलम्। तुण्डिने कपिलाख्याय श्रेष्ठाय ऋणहारिणे उद्दण्डोद्दण्डरूपाय श्रीगणेशाय मङ्गलम्। कष्टहर्त्रे द्विदेहाय भक्तिष्टजयदायिने विनायकाय विभवे श्रीगणेशाय मङ्गलम्। सच्चिदानन्दरूपाय निर्गुणाय गुणात्मने वटवे लोकगुरवे श्रीगणेशाय मङ्गलम्। श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च श्रीराजराजसेव्याय श्रीगणेशाय मङ्गलम्। श्रीचामुण्डाकृपापात्र श्रीकृष्णेन्द्रविनिर्मितां विभूतिमातृकारम्यां कल्याणैश्वर्यदायिनीं श्रीमहागणनाथस्य शुभां मङ्गलमालिकां यः पठेत् सततं वाणीं लक्ष्मीं सिद्धिमवाप्नुयात्। श्रीगणपति देवार्पणमस्तु। अथ श्री वक्रतुण्ड गणेश कवचम्। मौलिं महेशपुत्रो व्यात् भालं पातु विनायकः। त्रिनेत्रः पातु मे नेत्रे शूर्पकर्णोऽवतु श्रुति। हेरम्बो रक्षतु घ्राणं मुखं पातु गजाननः। जिह्वां पातु गणेशो मे कण्ठं श्रीकण्ठवल्लभः। स्कन्धौ महाबलः पातु विघ्नः पातु मे भुजौ। करौ परशुभृत् पातु हृदयं स्कन्दपूर्वजः। मध्यं लम्बोदरः पातु नाभिं सिन्दूरभूषितः। जघनं पार्वतीपुत्रः सखिनी पातु पाशभृत्। जानुनी जगतां नाथो जङ्घे मूषकवाहनः। पादौ पद्मासनः पातु पादाधो दैत्यदर्पः। एकदन्तोग्रतः पातु पृष्ठे पातु गणाधिपः। पार्श्वयोर्मोदकाहारो दिग्विदिक्षु च सिद्धिदः। व्रजतस्तिष्ठतो वापि जाग्रतः स्वपतोष्णतः। चतुर्थी वल्लभो देवः पातु मे भुक्तिमुक्तिदः। इदं पवित्रं स्तोत्रं च चतुर्थ्यां नियतः पठेत्। सिन्दूररक्तः कुसुमैर्दूर्वया पूज्य विघ्नपम्। राजा राजसुतो राज पत्नी मन्त्री कुलं चलं। तस्यावश्यं भवेद्वश्यं विघ्नराजप्रसादतः। समन्त्रयन्त्रं यः स्तोत्रं करे संलिख्य धारयेत्। धनधान्यसमृद्धिः स्यात् तस्य नास्त्यत्र संशयः। अस्य मन्त्रः ऐं क्लीं ह्रीं वक्रतुण्डाय हुं
रसलक्षं सदैकाग्र्यः षडङ्गन्यासपूर्वकं हुत्वा तदन्ते विधिवत् अष्टद्रव्यं पयोघृतं यं यं काममभिध्यायन् कुरुते कर्म किञ्चन तं तं सर्वमवाप्नोति वक्रतुण्डप्रसादतः। भृगुप्रणीतं यः स्तोत्रं पठते भुवि मानवः भवेदव्याहतैश्वर्यः स गणेशप्रसादतः। अथ श्री महागणपति मंगलमालिका स्तोत्र। श्रीकण्ठप्रेमपुत्राय गौरीवामाङ्कवासिने द्वात्रिंशद्रूपयुक्ताय श्रीगणेशाय मङ्गलम्। आदिपूज्याय देवाय दन्तमोदकधारिणे वल्लभाप्राणकान्ताय श्रीगणेशाय मङ्गलम्। लम्बोदराय शान्ताय चन्द्रगर्वापहारिणे गजाननाय प्रभवे श्रीगणेशाय मङ्गलम्। पञ्चहस्ताय वन्द्याय पाशाङ्कुशधराय च श्रीमते गजकर्णाय श्रीगणेशाय मङ्गलम्। द्वैमातुराय बालाय हेरम्बाय महात्मने विकटायाखुवाहाय श्रीगणेशाय मङ्गलम्। कृष्णशृङ्गायाजिताय क्षिप्राभीष्टार्थदायिने सिद्धिबुद्धिप्रमोदाय श्रीगणेशाय मङ्गलम्। विलम्बियज्ञसूत्राय सर्वविघ्ननिवारिणे दूर्वादलसुपूज्याय श्रीगणेशाय मङ्गलम्। महाकायाय भीमाय महासेनाग्रजन्मने त्रिपुरारिवरोद्धात्रे श्रीगणेशाय मङ्गलम्। सिन्दूररम्यवर्णाय नागबद्धोदराय च आमोदाय प्रमोदाय श्रीगणेशाय मङ्गलम्। विघ्नकर्त्रे दुर्मुखाय विघ्नहर्त्रे शिवात्मने सुमुखायैकदन्ताय श्रीगणेशाय मङ्गलम्। समस्तगणनाथाय विष्णवे धूमकेतवे त्र्यक्षाय फालचन्द्राय श्रीगणेशाय मङ्गलम्। चतुर्थीशाय मान्याय सर्वविद्याप्रदायिने वक्रतुण्डाय कुब्जाय श्रीगणेशाय मङ्गलम्। तुण्डिने कपिलाख्याय श्रेष्ठाय ऋणहारिणे उद्दण्डोद्दण्डरूपाय श्रीगणेशाय मङ्गलम्। कष्टहर्त्रे द्विदेहाय भक्तिष्टजयदायिने विनायकाय विभवे श्रीगणेशाय मङ्गलम्। सच्चिदानन्दरूपाय निर्गुणाय गुणात्मने वटवे लोकगुरवे श्रीगणेशाय मङ्गलम्। श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च श्रीराजराजसेव्याय श्रीगणेशाय मङ्गलम्। श्रीचामुण्डाकृपापात्र श्रीकृष्णेन्द्रविनिर्मितां विभूतिमातृकारम्यां कल्याणैश्वर्यदायिनीं श्रीमहागणनाथस्य शुभां मङ्गलमालिकां यः पठेत् सततं वाणीं लक्ष्मीं सिद्धिमवाप्नुयात्। श्रीगणपति देवार्पणमस्तु।